श्रीमात्रे नमः. ओम श्री गुरुभ्यो नमः. श्री सौंदर्य लहरी श्लोक नंबर 6. धनुः पौष्पं मौर्वी मधुकरमयी पंचविशिकाः वसन्तः सामन्तो मलयमरुधायोधनरतः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगतितमणङ्गो विजयते. धनुः पौष्पं मौर्वी मधुकरमयी पंचविशिकाः वसन्तः सामन्तो मलयमरुधायोधनरतः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगतितमणङ्गो विजयते. धनुः पौष्पं मौर्वी मधुकरमयी पंचविशिकाः वसन्तः सामन्तो मलयमरुधायोधनरतः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगतितमणङ्गो विजयते. धनुः पौष्पं मौर्वी मधुकरमयी पंचविशिकाः वसन्तः सामन्तो मलयमरुधायोधनरतः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगतितमणङ्गो विजयते. धनुः पौष्पं मौर्वी मधुकरमयी पंचविशिकाः वसन्तः सामन्तो मलयमरुधायोधनरतः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगतितमणङ्गो विजयते.